श्रीतुलसीस्तोत्रम्। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्याशक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्याशक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्याशक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्।
या दृष्टा निखिलाघसङ्गसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गसमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा
तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः।
पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता। न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता। न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता। न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे। नमस्ते नारदनुते नारायण मनः प्रिये।
पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी
स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्मबालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन गोकोटिदानसदृशं फलमाशु च स्यात्। या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरूपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः।
ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। पापानि यानि रविसूनुपटस्थितानि गोब्रह्म बालपितृमातृवधादिकानि नश्यन्ति तानि तुलसीवनदर्शनेन। गोकोटिदानसदृशं फलमाशु च स्यात् या दृष्टा निखिलाघसङ्गशमनी स्पृष्टा वपुः पावनी। रोगाणामभिवन्दिता निरसनी सिक्तानन्तकर्त्रासिनी। प्रत्याशक्तिविधायिनी भगवतः कृष्णस्य संरूपिता। न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। ललाटे यस्य दृश्ये तुलसीमूलमृत्तिकायमस्तं नेक्षितुं शक्तः किमु दूता भयङ्कराः। तुलसीकाननं यत्र यत्र पद्मवनानि च वसन्ति वैष्णवा यत्र तत्र सन्निहितो हरिः। पुष्कराद्यानि तीर्थानि गङ्गाद्यः सरितस्तथा वासुदेवादयो देवाः वसन्ति तुलसीवने। तुलसी श्रीसखी शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। इति श्री तुलसी स्तोत्रम् श्री तुलसीदेव्यार्पणमस्तु। ओम श्री तुलसीदेव्यै नमः।